तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वग्नव्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्चित पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः देवा यद्यज्ञं तन्वानाः अबन्धन् पुरुषं पशुं तं यज्ञं बहिर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्चये तस्माद्यत्नात् सर्वहुतः संभृतं पृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याच्छये तस्माद्यज्ञात् सर्वहुतः रुचत्सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्ञाता अजावयः यत्पुरुषं व्यदुदुः कथिता व्यकल्पयन् मुखं किमस्य को बाहु कावो रूपादा उच्येते।